जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। सर्गः टु श्लोक नंबर 1। अथ द्वितीयः सर्गः। ससागरमनाधृष्यमतिक्रम्य महाबलः चित्रकूटस्य तटे लङ्कां स्थितस्वस्थो ददर्शः। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्ततस्तत्र बभौ पुष्पमयो हरिः। योजनानां शतं श्रीमांस्तीर्पाप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र न ग्लानिमधिगच्छति। शतान्यहं योजनानां प्रमेयं सुबहून्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनम्। स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः जगाम वेगवान् लङ्कां लङ्घयित्वा महोदधिम्। शाद्वलानि च नीलानि गन्धवन्ति वनानि च मधुमन्ति च मध्येन जगाम नगवन्ति च। शैलांश्च तरुसञ्छन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनूमान् प्लवगर्षभः। स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च स नगाग्रे स्थितां लङ्कां ददर्श पवनात्मजः। सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च उटजान् केतकानपि। प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्छदांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान्। जानकीकान्तस्मरणं जय जय राम राम।